विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात् सताञ्चेतः क्षेत्रे वपति तव कामाक्षिचरणः महासंवित्सस्य प्रकरवरबीजानि गिरिसुते। विवेक अंभः भास् महाप्रणः विवेकांभः विसर्ग changes to s स्रोतः so विवेकांभस्रोतः विसर्ग changes to s again स्नपन परिपाटी शिशिरिते विवेकांभस्रोतस्नपन परिपाटी शिशिरिते is a compound word समीभूते is a compound word भास् महाप्रणः शास्त्र स्मरण हल संकर्षण वशात् शास्त्रस्मरणहलसङ्कर्षणवशात् is a compound word विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात् सतां चेतः क्षेत्रे is a compound word चेतः the visarga changes to jihvamulya क्षेत्रे चेतः क्षेत्रे सताञ्चेतः क्षेत्रे because of sandhi anuswara changes to new there vapati तव कामाक्षि चरणः महासंवित्सस्य प्रकरवरबीजानि is a compound word महासंवित्सस्य प्रकरवरबीजानि गिरिसुते is a compound word सताञ्चेतः क्षेत्रे वपति तव कामाक्षिचरणः महासंवित्सस्य प्रकरवरबीजानि गिरिसुते विवेकाम्भस्रोतस्नपनपरिपाटी शिशिरिते समीभूते शास्त्रस्मरणहलसङ्कर्षणवशात् सताञ्चेतः क्षेत्रे वपति तव कामाक्षिचरणः महासंवित्सस्य प्रकरवरबीजानि गिरिसुते दधानो मन्दारस्तबकपरिपाटीन्नखरुचा वहन्दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासन्नः प्रचुरयतु कामाक्षिचरणः विकासी वासन्तः समय इव ते शर्वदयिते दधानः becomes dadhano because of sandhi second dhas mahapranah mandara stabaka paripatim all together is a compound word mandara stabaka paripatim nakharucha is a compound word khas mahapranah mandara stabaka paripatin nakharucha because of sandhi anuswara changes to nu there vahan deeptam shona अंगुली शोणांगुलिपटल चाम्पेय कलिकाम शोणांगुलिपटल चाम्पेय कलिकाम is a compound word दधानो मन्दारस्तबकपरिपाटीन्नखरुचा वहन्दीप्तां शोणांगुलिपटल चाम्पेय कलिकाम अशोक उल्लासम अशोकोल्लासम is a compound word नह अशोकोल्लासन्नः because of sandhi anuswara changes to nu there naha visarga changes to upadhamaniya prachurayatu naf prachurayatu because of sandhi kamakshi e is short there charanah vikasi vasantah visarga changes to su there samayah vasantas samayah because of sandhi samayah the visarga is dropped because of sandhi iva te sharvadayite is a compound word अशोकोल्लासन्नः प्रचुरयतु कामाक्षिचरणः विकासी वासन्तः समय इव ते शर्वदयिते दधानो मन्दारस्तबकपरिपाटीन्नखरुचा वहन्दीप्तां शोणाङ्गुलिपटलचाम्पेयकलिकाम् अशोकोल्लासन्नः प्रचुरयतु कामाक्षिचरणः विकासी वासन्तः समय इव ते शर्वदयिते